ॐ नमो गणेभ्यो गणपतिभ्यश्चमो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चमो नमो नमो वृषद्धो वृषपतिभ्यश्चमो नमो नमो वीरुपेभ्यो विश्वरूपभ्यश्चमो नमो नमः गणपतये स्वाहा। ॐ मङ्गलमीलधीपदं समूढमस्वागं श्री स्वाहा। ॐ ब्रह्मज्ञानं प्रथमं पुरस्तादिश्रीमतः सुरसोमेन यावः सुमगङ्गा उपमा सुनिष्ठाः सुतश्चयोनि मतसञ्चवी महाब्रह्मणे स्वाहा। ॐ नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च रुद्राय स्वाहा। सभी लोग देंगे। ॐ हरिः मा सहस्रशीर्षा सहस्राक्षः सहस्रपाद सभूमिगुं सर्वतः यतिष्ठदशाङ्गुलं मा नारायणाय स्वाहा। पुरुषदेहेतदं सर्वं यद्भूतं यद्भाव्यं मावतामृतविशेषाणो यदन्येनातिलोहति नारायणाय स्वाहा। एतावानस्य महिमातो जायास्य पूरुषः पादोषभूतानि त्रिपादस्यामृतं दिवि नारायणाय स्वाहा। त्रिपादोर्ध्वाबुदेकपुरुषः पादोषेहा भवत् पुनः ततो विश्वं जग्रामतिशासनानसनेभि नारायणाय स्वाहा। ततो विराजजायतद्विराजोऽवधिपूरुषः सज्जातोऽवतरिच पश्चात् भूमिमतो पुरा नारायणाय स्वाहा। तस्मादज्ञा सर्वभूतः संवृतं बृहदाज्यं मापचोष्टानि चक्रे वायव्या नारण्या ग्रामाश्च नारायणाय स्वाहा। तस्मादज्ञा सर्वभूतरिचः सामान्यजगिरे छन्दागुंसि जगिरे तस्माजो तस्मादजायत नारायणाय स्वाहा। तस्मादस्माजजायन्त जे केचोभयादतः गावो हजगिरे तस्मात् समाजाताय जावयः नारायणाय स्वाहा। तं यज्ञं बर्हिः प्रोक्षं बर्हं जातमग्रतः तेन देवाय जन्त साध्यार्घितस्य जय नारायणाय स्वाहा। यत्पुरुषं वदतः कथिता विकल्पयन्नामुखं किमस्यासति किं बाहो किमरोपादावुचेते नारायणाय स्वाहा। ब्राह्मणोऽसमुखमासीद्बाहो राजन्यः कृतः ऊरूरतलजद्वैश्यः पदभ्यागुं शूद्रो वजायत नारायणाय स्वाहा। चन्द्रमा मनसो जातचक्षोः सूर्यो वजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नारायणाय स्वाहा। नाभ्यायासीदन्तरिषुगुं शिश्रौ देवः सममरतत पदभ्यां भूमृषः श्रोत्रा तथा लोकान् कल्पयन् नारायणाय स्वाहा। यत्पुरुषेण हविषा देवा जजमतन्वत वसन्तोषासीदाजं ग्रीष्मेदमः शरद्धवेः नारायणाय स्वाहा। सप्ताशासनपरधेस्त्रे सप्तसमितः कृताः देवाय दिगन्तनमाननाय अभ्यनन् पशुम्मा नारायणाय स्वाहा। जगेन जगमे जन्तदेवस्थानि धर्माणि प्रथमन्यासन्न तेहनाकं महिमानः सङ्क्रियत पूर्वे साध्याः सन्ति देवाः नारायणाय स्वाहा। अभ्यः संवृतः पृथग्दैरसाचिरिषुकर्मणः समवर्तकाले तस्य त्वष्टापृधुर्पमेति तन्मर्त्यस्य देवत्वमाजानमग्रे नारायणाय स्वाहा। वेदाहमेतं पुरुषं महान्तमादित्यवर्ण तमसं पुरस्तात् तमेव विद्युत्वा तुमृतुमेति नान्यबन्धा विगते जनाय नारायणाय स्वाहा। प्रजापतिश्चरितगर्भे यन्तर्जायमानो बहुधा विराजते तस्य योनि परिपश्यन्ति धीराः तस्थर्भुवनानि स्वाहा नारायणाय स्वाहा। यो देवेभ्यो वादपति यो देवानां पुरोहितः पुरो यो देवेभ्यो जातनमो रोचाय ब्रह्मणे नारायणाय स्वाहा। रोचं ब्रह्मं जनयन्तो देवा अग्रे तदब्रुवं यस्तते ब्राह्मणो विद्यातस्य देवा असन्वसे नारायणाय स्वाहा। तिष्ठते लक्ष्मीशपटनं बहोरापि पार्श्वे नक्षत्राणि रूपमशिनो व्यातं मायतं निधार मुम्बैधार सर्वलोकं महिधारः नारायणाय स्वाहा। ॐ हिरण्यवर्णां भरणिं सुवर्णस्प्रजान चन्द्राधरणमयि लक्ष्मो जातवेदो मयामह स्वाहा। तां मयामह जातवेदो लक्ष्मीमर्पगामने यस्या हरियं विन्देयं गामो संवर्धानहं स्वाहा। असपूर्वार्थं मध्यामस्ति नादप्रमोदनीं श्रियमदेवीमुपाहवे श्रीरामदेवीजुषतां स्वाहा। तां सुस्मृतां हिरण्यप्राकारामाद्राजलं तीर्थेष्टा तर्पयन्ति परितस्थिता पद्मपर्णातामिहोपहवे श्रियं मा स्वाहा। चन्द्राप्रभासां देशाजलं श्रियं लोके देवि दुष्टामदारां तां पद्मिनीं शरणं प्रपद्ये। अलक्ष्मीन सदा तां वरणे स्वाहा। आदित्यवर्णे तपसोरिजातो वनस्पतिर्वृक्षोऽथविलवादस्या फलानि तपसारुदन्तो मायान्तराश्रमह्या लक्ष्मीं स्वाहा। उपैतुं मामदेव समः क्रीतिश्च मणिना सह प्रादुर्भूतो राष्ट्रस्मिन् कृत्मेघं ददातु मे स्वाहा। शक्तिप्राप्तसामलां ज्येष्ठां लक्ष्मीमनासाम्यहं भूतिमसिं रेधिं च सर्वा निर्गुणदं मे गृहात् स्वाहा। गन्धं द्वारां दुराधर्षा नित्यं पुष्टा करीषणीमीश्वरी सर्वभूतानां काम्योपाहवे श्रियं स्वाहा। मनसः काममामकोटिं वाचं सत्यमसीमहि पशूनां रूपमन्यसा मयि श्रियः श्रीयतां यशः स्वाहा। करदमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पदमालिनीं स्वाहा। आपः श्रियं सुगन्धानि चिङ्गलितं वसमे गृहे च देवी मातरं श्रियं वासय मे कुले स्वाहा। आद्रां पुष्करणीं पुष्टि पिङ्गला पद्ममालिनीं चन्द्राभरणमयि लक्ष्मीं जातवेदो मया वह स्वाहा। आद्रां यः करणीं ज्येष्ठिं सुवर्णां हेममालिनीं सूर्याहिरणमयि लक्ष्मीं जातवेदो मया वह स्वाहा। तां मया वह जातवेदो लक्ष्मीमर्पगामने यस्या हिरण्यं प्रभूतो गावो द्वास्वानदिज्ञेयं पुरगाणं स्वाहा। या सूचे प्रेतो भूत्वा भूयादा जन्मनमहं सूक्तं पञ्चदशस्य श्रीकामं शतमं जपेत स्वाहा। इष्टदेवताभ्यो नमः स्वाहा। कुलदेवताभ्यो नमः स्वाहा। ग्रामदेवताभ्यो नमः स्वाहा। वास्तुदेवताभ्यो नमः स्वाहा। स्थानदेवताभ्यो नमः स्वाहा। ब्रह्मदेवेभ्यो नमः स्वाहा। भगवती देवी देवीभ्यो नमः स्वाहा। साधु ब्रह्मणेभ्यो नमः स्वाहा। आदिशक्ति दुर्गा देव्यै नमः स्वाहा। महाकाल्यै नमः स्वाहा। महालक्ष्म्यै नमः स्वाहा। महासरस्वत्यै नमः स्वाहा। श्री सीतारामाभ्यां नमः स्वाहा। श्री रामचंद्राभ्यां नमः स्वाहा। श्री रामभद्राय नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। सर्वाभ्यो देव्येभ्यो नमः स्वाहा। गंगादि सर्वतीर्थेभ्यो नमः स्वाहा। ओम हनु हनुमते नमः स्वाहा। खड़ा हो जाइए। मन में ऐसा भाव करिए कि हे ब्रह्म बाबा, निरंतर हम सबके गांव में, क्षेत्र में, समाज में, हम सबके परिवार में सुख समृद्धि बनी रहे और पुनः जो है कि अग्रिम कार्यक्रम करने के लिए हम सबके मन में उत्साह बना रहे। इस कार्यक्रम को सफल बनाने में आपकी कृपा सदैव हम सभी पर बनी रहे। जब सभी लोग सुखी रहेंगे, आरोग्य रहेंगे, समृद्धि रहेंगे, श्रद्धा भाव रहेगा, पुनः इसी अवसर पर आपको अग्रिम वर्ष में आपका स्थान पर आयोजन किया जाएगा। इसी मनोभाव से इस आयोजन की पूर्णाहुति आज किया जाए। ओम पूर्णः पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। अयं पूर्णाधरवि परापत सपूर्णा पुनरापत वैष्णवविक्रणवः इखपुरजगं सतक्रतो। ओम पूर्णाहुत्यै स्वाहा। बोले प्रभु श्री गुरु जी महाराज की जय। बोले श्री सीताराम राम भगवान की जय। जो भी अवशिष्ट सामग्री बची है उसको अपने तरीके से अग्नि में समर्पण करेंगे। हाँ। रामाश्रय जी आरती हो। बैठ जाइए। तर्पयामि, उसी में के जल ऊपर और नीचे। हाँ। तर्पयामि, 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 तर्पयामि। सबके शरीर को छोड़ दीजिए। मारोग्यामि कल्याणमस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। खड़े हो जाइए आप लोग, आरती में खड़े ही हो जाते हैं। ओम इदगं हविः प्रजननं मे असुरसवीरगं सर्वगणगं स्वस्तये आत्मसने प्रजासने पशुसने लोकसने भयसने अग्नेः प्रजां बहोलं मे करोत्पन्नं पयोरेतो भस्मासु धत्वा यारार्तिपार्थिगं रजः पृथुरप्रायिदिवगं सदा बृहतिष्ठ आत्वेखां वर्तते तमः चन्द्रमं मनसो जातचक्षुः सूर्यो वजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। आरार्तिक्यं दर्शयामि नमस्करोमि। अस्थानदेवताभ्यो नमः, अस्थानदेवताभ्यो नमः। आरती गाइए आप लोग।